ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् सप्तदशाधिकशततमः सर्गः। सीतापातिव्रत्य प्रशंसा। राघवस्त्वतया तेषु तपस्विषु विचिन्तयन् न तत्रारोचयद्वासम् कारणैर्बहुभिस्तथा। इह मे भरतो दृष्टः मातरश्च सनागराः सा च मे स्मृतिरन्वेति तान्नित्यमनुशोचतः। स्कन्धावारनिवेशेन तेन तस्य महात्मनः हयहस्तिकरीशै च उपमर्तकृतो भृशम् तस्मादन्यत्र गच्छामः इति सञ्चिन्त्य राघवः प्रादिष्टदश वैदेह्या लक्ष्मणेन च सङ्गतः। सोद्रेराश्रममासाद्य तं ववन्दे महायशाः तं चापि भगवानत्रिः पुत्रवत् प्रत्यपद्यत। स्वयमादित्यमादिश्य सर्वमस्य सुसत्कृतं सौमित्रीं च महाभागां सीतां च समसान्त्वयन् पत्नीं च समनुप्राप्तां वृद्धामामन्त्यसत्कृतां सान्त्वयामास धर्मज्ञः सर्वभूतहिते रतः। अनसूयां महाभागां तापसीं धर्मचारिणीं प्रतिगृह्णीष्व वैदेहीम् अब्रवीदृषि सत्तमः। रामाय शाचचक्षेतां तापसीं धर्मचारिणीं दशवर्षाण्यनावृष्ट्या दग्धे लोके निरन्तरं। यया मूलफले सृष्टे जाह्नवी च प्रवर्तिता उग्रेण तपसा युक्ता नियमै चाप्यलङ्कृता। दशवर्षसहस्राणि यया तप्तं महत्तपः अनसूया व्रतैः स्नात्वा प्रत्यूहा च निवर्तिताः। देवकार्यनिमित्तं च यया सन्त्वरमानया दशरात्रं कृता रात्रिः सेयं मा देवतेनग। तामिमां सर्वभूतानां नमस्कार्यां यशस्विनीम् अभिगच्छतु वैदेही वृद्धामक्रोधनां सदा। अनसूयेति या लोके कर्मभिख्यातिमागताम् एवं ब्रुवाणं तं ऋषिं तदेत्युक्त्वा स राघवः सीतामुवाच धर्मज्ञां इदं वचनम् उत्तमं राजपुत्री श्रुतं त्वेदत् मुनेरस्य समीरितं। श्रेयोर्तमात्मनः शीघ्रम् अभिगच्छ तपस्विनीं सीता त्वेदद्वच श्रुत्वा राघवस्य हितैषिणः तामत्रिपत्नीं धर्मज्ञाम् अभिचक्राम मैथिली शिथिलां वलितां वृद्धां जरापाण्डरमूर्धजां सततं वेपमानाङ्गीं प्रभाते कदलीं यतां तां तु सीता महाभागाम् अनसूयां पतिव्रताम् अभ्यवादयदव्यग्रां स्वं नाम समुदाहरन् अभिवाद्य च वैदेहीं तापसीं तामनिन्दितां बद्धाञ्जलिपुटा हृष्टा पर्यपृच्छदनामयं। ततः सीता महाभागां दृष्ट्वा तां धर्मचारिणीं सान्त्वयन्त्यब्रवीत् दृष्टा दिष्ट्या धर्ममवेक्षसे त्यक्त्वा ज्ञातिजनं सीते मानमृद्धिं च भामिनीम्। अवरुद्धं वने रामं दिष्ट्या त्वम् अनुगच्छसि नगरस्थो वनस्थो वा शुभो वा यदि वा शुभः। यासां स्त्रीणां प्रियो भर्ता तासां लोका महोदयाः दुःशीलकामवृत्तो वा धनैर्वा परिवर्जितः। स्त्रीणामार्यस्वभावानां परमं दैवतं पदिः नादो विशिष्टं पश्यामि बान्धवं विमृशन्त्यहं। सर्वत्र योग्यं वैदेही तपकृतमिवाव्ययं नद्वेवम् अवगच्छन्ति गुणदोषम् असस्रियः। कामवक्तव्यहृदयाः वर्धुनादाचरन्ति याः प्राप्नुवन्त्ययशश्चैव धर्मभ्रंशं च मैथिलीम्। अकार्यवशमापन्नाः स्त्रियो या खलु तद्विताः
त्वद्विदास्तु गुणैर्युक्ताः दृष्टलोकपरावराः स्त्रियः स्वर्गे चरिष्यन्ति यथा धर्मकृतस्तदा तदेव मेनं त्वमनुव्रता सदि पतिव्रतानां समयानुवर्तिनि भवस्व भर्दुः सह धर्मचारिणि यशश्च धर्मं च ततः समाप्स्यसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे सीतापातिव्रत्यप्रशंसा नाम सप्तदशाधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।